निशांति। ओम अधः पुरुषः वै नारायणो कामयत प्रजा सृजयेति। नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च। खं वायुज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वासादित्या रुद्रावसवः सर्वाणि छन्दागुंसि। नारायणदेवस्मत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ओम अधनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः। नारायण एवेदगं सर्वं यद्भूतं यच्च भव्यं। निष्कलो निरंजनो निर्विकल्पो निराख्यातः सिद्धो देव एको नारायणः। न द्वितीयो अस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेतु नम इति पश्चात् नारायणेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायण इति पञ्चाक्षराणि। एतद्वै नारायणस्याष्टाक्षरपदं यो ह वै नारायणस्याष्टाक्षरं पदमत्येति। अनपप्रवः सर्वमायुरेति विन्दते प्राजापत्यगुं राजस्पोषं गौपत्यं। ततोऽमृतत्वं स्नुते ततोऽमृतत्वं स्नुत इति। एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति। तानेकधा समहरत्तदेकदोमिति यमुक्तमुच्यते योगिजन्मसंसारबन्धनात्। ओं नमो नारायणाय इति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति। तदिदं परं पुण्डरीकं विज्ञानघनं तस्माद्दिवान्दान्मात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनं सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मम्। एतदधर्वशिरो धीयते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति। माध्यनिन्दमादित्याधुको माधीयानः पंचपातको विपातकाः प्रमुच्यन्ते। सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति। एवं वेद इत्युपनिषदु सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै।